सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्दा गोविन्द नारायणाखिल गुरो भगवन्नमस्ते 99வது दशकम् भगवन् महिमानुवर्णनम् முதல் श्लोकम् विष्णो वीर्याणि को वा कथयतु धरणे कश्चरेणुन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितम् मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमम् धाम तस्याभियायाम् तद्भक्ता यत्र माद्यन्ति अमृतरसमरन्दस्य यत्र प्रवाहः। இரண்டாவது श्लोकम् आद्याया शेषकर्त्रे प्रतिनिमिष नवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्म यो वा महदिह महतो वर्णयेत्सोऽयमेव प्रीतपूर्णो यशोभिः त्वरितमभिसरेत् प्राप्यमन्ते पदं ते। மூன்றாவது श्लोकम् हे स्तोतारः कवीन्द्राः तमिह खलु यथा चेत यद्वे तथैव व्यक्तं वेदस्य सारम् प्रणुवत जननोपात्तलीला कथाभिः जानन्तश्चास्य नामानि अखिल सुखकरानीति संकीर्तयध्वम् हे विष्णु कीर्तनाद्यैः तव खलु महतः तत्त्वबोधम् भजेयम्। नान्दावद् श्लोकम् विष्णो कर्माणि सम्पश्यत मनसि सदा यैः स धर्मान् बध्नात् यानि द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत्क्षेमकारी ईक्षन्ते योगसिद्धाः परमपदमनिशम् यस्य सम्यक् प्रकाशम् विप्रेन्दा जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते। ऐन्दावद् श्लोकम् नो जातो जायमानोऽपि च समधिगतः त्वन्महिम्नो वसानम् देव श्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तं त्वां संस्तौमि नानाविधनुति वचनैः अस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके। आरावद् श्लोकम् आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे दधुस्त्वाम् यत्त्रय्येव जीवा जलशयन हरे सङ्गता ऐक्यमापन् तस्याजस्य प्रभोते विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रं यत्किलाहुः कनकधरणिभृत् कर्णिकं लोकरूपम्। ఏడవది శ్లోకం हे लोका विष्णुरेतद् भुवनमजनयत् तन्न जानीथ यूयम् युष्माकं ह्यन्तरस्थम् किमपि तदपरम् विद्यते विष्णुरूपम्
निहार प्रख्यमायां परिवृत मनसो मोहिता नामरूपैः प्राणप्रीत्यैकतृप्ताः चरथमखपरा हन्तनेच्छा मुकुन्दे। एटावद् श्लोकम्। मूर्ध्नामक्ष्मां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वम् तत्प्रोक्तं यापि तिष्ठन् परिमित विवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहीन्द्रियादिषु आविष्टो उद्गतत्वात् अमृतसुखरसं चानुभुङ्क्षे त्वमेव। 9वद् श्लोकम्। यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतोऽनन्तशुद्ध ज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत् स्तोकस्ते भागये वा किल भुवनतया दृश्यते त्र्यंशकल्पम् भूयिष्ठं सान्द्रमोदात्मकम् उपरि ततो भाति तस्मै नमस्ते। 10वद् श्लोकम्। अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्वं व्यक्तं चाप्येतदेव स्फुटममृतरसां बोधिकल्लोलतुल्यम् सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्ति मूर्तिं ते संश्रयेऽहम् पवनपुरपते कृष्णा पाहि मां सर्वरोगात्। ॐ सर्वत्र गोविन्दनाम संकीर्तनम्। गोविन्द गोविन्द नारायणाखिल गुरो भगवन् नमस्ते।